श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गोधरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता वृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामतो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम् वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयोदह्नि भौमस्य मङ्गलं बहुपुष्पक्यैः सर्वः नश्यति पीडा च तस्य ग्रहकृतध्रुवम्। इति श्री स्कान्दपुराणे श्री अङ्गारकस्तोत्रम्।